आइकोनिक सप्ताहस्य समारोहस्य कार्यक्रमे उपस्थित अस्माकं पंचायत राज मंत्रालयस्य सचिव माननीय सुनील कुमार जीवः, ग्रामीण विकासस्य सचिव माननीय नागेंद्रनाथ सिन्हा जीवः, अतिरिक्त सचिवः माननीय चंद्रशेखर कुमार जीवः यद् अस्माभिः मार्गदर्शनं दत्तवान्। ANDP निवासिनः प्रतिनिधि श्रीमती सुकोनोडा जीवः, संयुक्त सचिव आदरणीय रेखा यादव जीवः, उपस्थित बंधु भगिनश्च एवं विभिन्न मंत्रालयस्य सचिव महाभाग अन्यान्य अधिकारी जनाः। अस्मिन् कार्यक्रमे उपस्थित सज्जनाः अहं धन्यवादं ददामि। धनं तहिर् तस्य मूल्यं न भविष्यति। महाकुंभे मंथनं प्रचलति, विचाराणां मंथनं भवति इत्यर्थः। यत्र ज विचारः आगच्छति तत्र तस्य मूल्यं नास्ति। अहं सर्वदा वदामि यत् यदि मम रुपया एकः अस्ति तथा च भवतः रुपया एकः अस्ति तहिर् मम विचारः अस्ति तथा च भवतः विचारः अस्ति। भवान् मा 1 रुपया याचितवान् तहिर् भवतः 2 रुपया प्राप्तं, किन्तु मम किमपि अवशिष्टं न भविष्यति। मम यत् विचारः अस्ति भवतः विचारः अस्ति। भवान् मम विचारं याचितवान्, अहं भवन्तं विचारं याचितवान्, तदा तयोः द्वौ विचारौ भविष्यतः। तथा च अस्मिन् यथार्थतया प्रतिष्ठित सप्ताहे अस्माकं पंचायत राज मंत्रालयस्य माध्यमेन अत्र आगतानां विविध वक्तॄणां माध्यमेन एतत् सर्वं दातुं कार्यं कृतम् अस्ति। विविध वक्तॄणां माध्यमेन अभवत्। अहं न दास्यामि यत् यथा वयम् अत्र दीपं प्रज्वलितवन्तः तथा अहम् अवदम् यत् अत्र एतत् विचार विमर्शः भवति, अतः विचारदीपः अत्र प्रज्वलितः इति अवगच्छतु। एतेन विचारदीपेन भवता कर्तव्ये कार्ये यत् सर्वम् अन्धकारं वर्तते तत् सर्वं समाप्तं भविष्यति। अहं तादृशं दावान् न करिष्यामि, परन्तु भवतः अत्र प्राप्तः विचारः यः भवतः आत्मविश्वासं वर्धितवान्, भवतः अन्तः आगतः आत्मविश्वासस्य कारणात् अहं निश्चितरूपेण दावान् करिष्यामि यत् भवान् इतः विचारान् गृह्णाति। यदि सर्वे जगतः अन्धकारः यदि सः अपि एकत्र आगच्छति तहिर् तस्य प्रकाशस्य नाशं कर्तुं न शक्नोति। सत्यमेव विचाराणाम् उत्पादः अस्ति। 11 तारीख 17 पर्यन्तं च यत् किमपि भवता इतः प्राप्तं तत् पुनः अत्र न पुनः वक्ष्यामि, परन्तु अहं भवद्भ्यः एकं वस्तु अवश्यमेव वक्ष्यामि। अहम् एकदा दन्तचिकित्सकस्य समीपं गतः, अतः मा चिकित्सां कुर्वन् अहं तस्य एकं द्वारम् उद्घाटितवान्। शटरः उद्घाटितः एव आसीत्, अतः मम नेत्राणि तस्य उपरि पतितानि, तस्य नेत्राणि मयि पतितानि। सः मा चिकित्सां कुर्वन् आसीत्। अहं तस्य लिखितस्य डायरीम् अपश्यम्। संवत्सरं लिखितवान्, मासं लिखितवान् यत् अस्मिन् वर्षे मया श्रीमती तस्य एकं वाहनम् आसीत्। सः लिखितवान् आसीत् यत् श्रीमती यानं कर्तव्यम् इति, ततः अस्मिन् वर्षे गृहं कर्तव्यम् अस्ति। एतत् सर्वं सः कार्यक्रमस्य डायरी पत्रिकायां लिखितवान्। अहम् अवदम्, किम् एतत् लिखितम्? एतत् मां प्रतिदिनम् अस्मारयति किं कर्तव्यं, कथं कार्यं कर्तव्यम्। एतत् भवता इतः कर्तव्यम् अस्ति, भवतः उपरि अस्ति, परन्तु भवतः समीपे ये 9 लक्ष्याः सन्ति ते सर्वे लिखन्तु।
2015 तः 2030 पर्यन्तं भवतः 15 वर्षाणि सन्ति। एतेषु 15 वर्षेषु भवन्तः कति वर्षेषु किं लक्ष्यं प्राप्तं शक्नुवन्ति? प्रतिदिनं प्रातः काले यथा अस्माकं चायस्य आवश्यकता वर्तते तथैव सः प्रेरयिष्यति एव। अत्रैव लिखत् यथा भवतः सर्वदा स्मरणं भविष्यति यत् भवता किं कर्तव्यम् इति, परन्तु भवन्तः एकान्ते एतत् कर्तुं न शक्ष्यन्ति। मया अपि श्वः उक्तम् आसीत् यत् एतादृशम् अस्ति यत् ग्रामस्य जनाः एकत्र आगच्छन्ति। एषः एव आरम्भः। एकत्र जीवनं प्रगतिः इति उच्यते, परन्तु मिलित्वा कार्यकरणं सफलता इति उच्यते। यदि भवन्तः सर्वैः सह मिलित्वा कार्यं कुर्वन्ति तर्हि अवश्यमेव सफलतां प्राप्नुवन्ति। परन्तु एतदर्थं भवता लक्ष्यं प्राप्तुं किमपि कर्तव्यम् अस्ति। अस्माकं एपीजे अब्दुल् कलाम साहबः सर्वदा एतत् वदति स्म, पुरुषः सदा स्वप्नं पश्यति, ये स्वप्नाः ते सुप्ताः आगच्छन्ति, न ते स्वप्नाः तान् स्वप्नान् पश्यतु ये अस्मान् निद्रां न ददति। अधुना भवद्भिः अस्माकं ग्रामस्य विकासाय एतस्य अस्थायी लक्ष्यस्य स्वप्नं द्रष्टव्यम्। गत्वा इतः एवं निद्रां कुरुत यथा ते अस्मान् निद्रां न ददति। एतत् अस्माकं प्रधानमन्त्रिणा चिन्तनं यावत् वयं न कुर्मः। अतः अद्य पश्यतु, अहं प्रथमदिनात् एव वदामि यत् भवान् सर्वे सौभाग्यशालिनः सन्ति यत् भवान् मार्गदर्शनं प्राप्नोति। अत्र प्रायः 5000 जनप्रतिनिधिः आगतवन्तः। ज्ञानं यत् भवन्तः जनाः अत्र प्राप्तवन्तः भवन्तः तत् न प्राप्तवन्तः, त्वमपि एतत् जानासि। परन्तु इतः प्रस्थाय यथा मया उक्तं, यदि भवान् एकं विचारम् अनस्मै ददाति तर्हि द्वौ भविष्यतः। अत्र 5000 जनाः आगतवन्तः, 30 लक्षः जनप्रतिनिधिः सन्ति। मुखप्रचारः महती वस्तु अस्ति। वयं कियत् अपि टीवी वादयामः तस्य महत्त्वं नास्ति। यदा त्वं मुखप्रचारं करिष्यसि इतः प्रस्थाय तस्य मुखप्रचारं कुरु यथा ये न आगतः ते पश्चात्तापं कुर्वन्ति यत् अहं किमर्थं तत्र न गतः, मम ज्ञानं न वर्धितं। यदि अहं गतः स्यात् तर्हि मया अपि तत् ज्ञानं प्राप्तं स्यात्। यथा अद्य सः वीडियो अत्र गच्छति, श्वः भवतः वीडियो अपि अत्र आगच्छेत्। अहं च प्रथम दिनात् अद्य पर्यन्तं पश्यन् शृणोमि च। ये अपि न दृष्टाः तेषां वचनं शृणोमि। भवद्भिः यः विश्वासः आगतः अत्र दिल्लीनगरे आगत्य ग्राम प्रमुखाय भाषणं दातुं न लघु कार्यम्। ग्राम प्रमुखः ग्रामेश्वरं दमनं कर्तुं प्रयतते, परन्तु दिल्लीनगरे अत्र आगत्य सः स्वग्रामे किं कार्यं कृतवान्, ग्रामे कृतं कार्यात् कार्यम् आगतम् इति कथयितुं सः एतावत् आत्मविश्वासं कथं प्राप्तवान्। तथा च अस्माकं पञ्चायत राज मन्त्रालयः, ग्राम्य विकास मन्त्रालयः अस्माकं प्रधानमन्त्रिणः चिन्तनम् अग्रे नेतुं यत् योगदानं कुर्मः तत् योगदानं भवान् वास्तवमेव आत्मसात्वान्। अतः एव भवान् एव वदति, अस्माकं भगिनी तत्र उपविष्टा अस्ति या सम्भवतः हिमाचल नगरस्य अस्ति। ते 10 निमेषात् न्यूनं प्राप्नुवन्ति स्म भाषणं कर्तुम्। अहम् इव अनुभवामि स्म यत् सा पूर्वजीवने प्राध्यापिका इव अनुभूयते स्म। खैर, तेषां कृते तालीवादनं कुर्मः। किमर्थं मया एतत् विडम्बितं, सः 10 निमेषेभ्यः न्यूनं प्राप्नोति, तस्य भावः सम्यक् अस्ति, परन्तु एकस्मिन् दिने आगमिष्यति यत् तस्य कार्यम् एतादृशं भविष्यति यत् वयं भवतः कृते तस्य 1 घण्टायाः व्याख्यानम्
स्थापयिष्यामः। सा तादृशं कार्यं करिष्यति। न कश्चित् भवन्तं निवारयितुं शक्नोति। परन्तु पश्यतु, एतत् एवम् अस्ति। भवन्तः अवश्यमेव दृष्टवन्तः यत् 11 दिनाङ्कात् अद्य पर्यन्तं यत् पाठितम् आसीत् तत् कथं साधयिष्यसि इति भवन्तः वदिष्यन्ति। तत् अतीव कठिनम् अस्ति। यः कर्म परिश्रमं करोति सः सत्यार्थे नेता उच्यते। 2014 तमे वर्षे यदा अस्माकं प्रधानमन्त्री आगतः तदा किं कृतवान्? सर्वप्रथमं प्रत्येकस्मिन् ग्रामे प्रकाशाः आसन्, प्रत्येकं ग्रामे शौचालयः आसन्। जनाः वदन्ति स्म यत् प्रधानमन्त्री किं लघु कार्यं करोति, परन्तु तस्य चिन्तनं तादृशम् आसीत् यत् अस्माकं ग्रामस्य निर्धनस्य कृते यत् वयं स्वातन्त्र्यस्य 70 वर्षेषु दातुं न शक्तवन्तः तत् प्रथमम् अस्मान् दातुं कार्यं कर्तव्यम् अस्ति। अतएव कठिनं भविष्यति। परन्तु यदि भवन्तः जनाः प्रयतन्ते तर्हि न प्राप्नुयुः इति वयं न मन्यामहे। एकम् आख्यानं वदामि। पर्वतारोहणस्य किं वदन्ति? तस्य पर्वतारोहणस्य स्पर्धा आसीत्। वयं मराठी भाषां स्पर्धां वदामः, भवन्तः हिंदी भाषां किं वदन्ति? परन्तु सः पर्वतः अतीव ऋजुः आसीत्। आरोहणम् अतीव कठिनम् आसीत्। ये द्रष्टुं गतवन्तः यस्मिन् भवन्तः कार्यं कुर्वन्ति जनाः तस्मिन् सर्वदा दोषान् प्राप्नुवन्ति, आरोहिष्यन्ति। ये शिक्षिताः आसन् तेषाम् अर्धं स्वयमेव आरोहति स्म, परन्तु एते जनाः उद्घोषयन्ति स्म, भ्राता त्वम् आरोहणं कर्तुं न शक्ष्यसि, आरोहणं कर्तुं न शक्ष्यसि। सः डिमोरल् इति कुर्वन् आसीत्, नकारात्मक वदनं। परन्तु तस्मिन् एकः पुरुषः आसीत्। सः समानरूपेण प्रयतते स्म। कति जनाः उद्घोषयन्ति स्म, भ्राता त्वं न आरोहितुं शक्नोषि, पतिष्यसि। पश्चात् यदा सः अवतीर्य तस्मै पुरस्कारं दत्तवान् तदा सर्वे भ्रातरं पृच्छितुम् आरब्धवन्तः। भ्राता कञ्चित् न सङ्गृहीतवान्। कियत् वयं भ्राता माम् आरोह्य? मा आरोह्य त्वं पतसि। कथम् आरोहसि? तस्य मित्राणि सर्वे अग्रे आगतवन्तः च उक्तवान्, किम् अस्मात् पृच्छसि? अस्मान् पृच्छतु, सः श्रोतुं न जानाति। यदि सः शृणोति स्म तर्हि सः आरोहणम् अपि न करोति स्म। मया भवन्तं वक्तव्यं यत् कस्यचित् वचनं न शृणुत। भवन्तः अवश्यमेव आरोहणं कर्तुं शक्नुवन्ति। इदं नवम लक्ष्यम्। एते 9 लक्ष्याणि भवन्तः प्राप्तुं समर्थाः भविष्यन्ति। परन्तु ये वदन्ति तेभ्यः अपि सकारात्मक ग्रहीतव्यम् अस्ति। सकारात्मक कथं गृह्यात्? सः धन्यवादं दातव्यः यत् कश्चन मां संशोधयति। एवं प्रकारेण यदि वयं सर्वे सर्वं सकारात्मक गृह्णामः तर्हि अहं मन्ये यत् एतत् एव अस्थायी लक्ष्यं भवद्भ्यः अवशिष्टम् अस्ति। भवान् एकं कुरु, 2 करोतु, 3 कुरु। परन्तु अहं मन्ये यत् पुनः वयं सम्मेलनं गृह्णामः तदा ते एव सरपञ्च जनाः अत्र आगत्य वदिष्यन्ति, महोदय वयं सर्वे मम ग्रामे 9 लक्ष्याणि प्राप्तवन्तः। कालः अपि अहम् अवदम् यत् एतदर्थम् अस्माभिः मानसिकतां परिवर्तयितुम् आवश्यकता वर्तते। तत् वयं न परिवर्तयामः, अतः समस्या अस्ति। मुम्बै कृते वयं शाङ्घाई करिष्यामः इति नारा सः दत्तवान् आसीत्। मुम्बै कृते वयं शाङ्घाई करिष्यामः इति नारा सः दत्तवान् आसीत्। तस्मिन् समये मम ऊर्ध्वता तावत् नासीत्। सः मुख्यमन्त्री आसीत्। अहं जिला पञ्चायतस्य उपाध्यक्षः आसम्। परन्तु अहं स्वमतं ददामि स्म यत् वयं कदापि मुम्बै नगरस्य शाङ्घाई नगरं कर्तुं न शक्ष्यामः। चीन देशः किमर्थं शाङ्घाई कृतवान्? चीन देशस्य प्रत्येकं व्यक्तिः चीन देशे निवसति इव अनुभवति,
अस्माभिः यथाशीघ्रम् अमेरिकादेशात् अग्रे गन्तव्यम्, परन्तु तत् तथा न भवति। अतः मुम्बै विषये यत् वयं शाङ्घाई नगरं कर्तुं न शक्ष्यामः, यतोहि भारते निवसन्तः प्रत्येकः व्यक्तिः मन्यते यत् अस्माभिः यथाशीघ्रम् अमेरिकादेशं गन्तव्यम् इति। तेषां मनसि अपि अस्माकं भेदः आसीत्। 2014 अद्य पर्यन्तं यदा प्रधानमन्त्री नरेन्द्र मोदी प्रधानमन्त्री अभवत् तदा यावत् एषः अन्तरः दूरीकृतः अस्ति। भवन्तः अवश्यं दृष्टवन्तः यदा प्रधानमन्त्री अस्मान् विदेशेषु आगच्छति, एतावन्तः जनाः स्वबाइट् दत्त्वा पुनः आशा अस्ति इति वदन्ति। अस्माकम् अन्तः या सामर्थ्यं वर्तते, अस्माकं देशस्य उन्नतिं कर्तुम् अस्माकं योगदानं कुर्वन्तु। एषः एव परिवर्तनः यः अस्माकं प्रधानमन्त्री आनयत्। तस्य कारणात् 8 वर्षेषु विश्वे भारतस्य सम्मानः वर्धितः अस्ति। तथा अहं मन्ये यत् सप्ताह एव वयम् अत्र आसन्, अतः तस्य वर्णनार्थं मम शब्दाः नास्ति, परन्तु जनाः यदा कथयन्ति तदा अपि मम रोचते, तथा भवद्भ्यः अपि रोचते। अद्य पर्यन्तं कदापि एतत् न भवत् इति। यदि एतादृशाः जनाः वदन्ति तर्हि प्रतिष्ठितः विशेषसप्ताहः सः सप्ताहः न अपितु भवतः जीवनस्य अनुभवः एव न पठितुं लिखितुं वा शक्यते। केवलं रिक्तं तत् अनुभवं च साझां कर्तुं शक्यते। अस्य सप्ताहस्य एतत् यथार्थं योगदानम् अस्ति, तदा भवन्तः करिष्यन्ति इति मम विश्वासः अस्ति। यत् 70% जनसंख्या ग्रामेषु अस्ति। यथा स्वः अस्माकं सरपञ्चः सः अवदत् यत् अहं दिल्लीनगरे कार्यं करोमि स्म, परन्तु अहं ग्रामं गत्वा शिरः अभवम्। सः अवदत् यत् अहं विज्ञानभवने अपि अत्र बहुवारम् आगतः, परन्तु अधुना अहं ग्रामप्रधानः भूत्वा कार्यं करोमि। अहं निश्चयेन वदामि यत् यदा भवन्तः 9 लक्ष्याणि प्राप्नुवन्ति, नगरे निवसन्ति, अहं ग्रामे निवसति, अहं कृषकस्य पुत्रः अस्मि। अहं तान् अवदम् यत् भवन्तः सर्वे IITians सन्ति, अहं कृषकः अस्मि। भवद्भिः मध्ये यः पुरुषः कृषिं करोति, यत् एते सर्वे जनाः ये ग्रामात् नगरे निवसन्ति ते पुनः ग्रामं प्रति आगमिष्यन्ति। यतोहि अस्माकं प्रधानमन्त्रिणां चिन्तनं महात्मा गान्धी स्वप्नग्रामं करणीयं, तथा च वयं सर्वे ये उपविष्टाः सन्ति अस्माकं चिन्तनम् अस्माकं प्रधानमन्त्री स्वप्नग्रामं करणीयं, तथा च एतयोः स्वप्नयोः ग्रामं कर्तुं भवद्भिः अस्माभिः सह मिलित्वा योगदानं दातव्यम्। अतः एव अहं सर्वदा वदामि यत् यदि मार्गः उत्तमः अस्ति तर्हि निश्चितरूपेण पृच्छतु। अतः एव अहं सर्वदा वदामि यत् यदि मार्गः उत्तमः अस्ति तर्हि निश्चितरूपेण पृच्छतु यत् मार्गः कुत्र गच्छति। यदि अस्माकं लक्ष्यं साधु तर्हि मार्गः कुत्र गच्छति इति प्रश्नस्य आवश्यकता नास्ति। अतएव इतः प्रस्थाय यत् किमपि भवन्तः वहन्ति तत्र भवद्भिः सह न स्थापयन्तु, तस्य वितरणस्य कार्यं कुरुत। तव ग्रामं तादृशं यत् तद्राज्यस्य सर्वे सरपञ्चाः यस्मात् आगताः तव ग्रामं द्रष्टुम् आगताः। एवं भवद्भिः स्वग्रामस्य निर्माणं कर्तव्यम्। अहं स्वः आरभ्य पश्यामि यत् प्रत्येकं ग्रामे एक प्रकारं कार्यं कृतं। केचन ग्रामाः स्वभावेन दानशीलाः सन्ति, तत्र ग्राम पञ्चायतैः सह बहु धनं भवति, किन्तु प्रकृतितः किमपि नास्ति। समग्रं सिमेण्ट् वनं निवसति, तत्र अहं सिमेण्ट् वने एतत् पश्यामि। वयम् एतत् कर्तुं न शक्ष्यामः, यतः समग्रं स्थानम् अस्माकं विकासे परिवृतम् अस्ति। अतः भवतः एषः अवसरः अस्ति, भवता एतत् न त्यक्तव्यम्। एतादृशाः 18 मन्त्रालयाः सन्ति। प्रत्येकस्य मन्त्रालयस्य योजना स्वग्रामेण सह सम्बद्धाः अस्ति। स्वग्रामे तत् प्राप्तुं योगदानं करिष्यति। वस्तुतः यथा मम पुरतः अस्माकं सर्वे वक्तारः अवदन्
यत् ग्रामं दारिद्र्यमुक्त ग्रामं कर्तव्यम् अस्ति। आत्मनिर्भर आधारभूत संरचना निर्माण करोमि। तदपि किंचित योजनां कृत्वा यदि भवन्तः कुर्वन्ति तहिर् तस्मिन् अपि सफलतां प्राप्स्यत्। यथा अहम् अपि किमपि नागेन्द्रजी प्रयतन्ते। मम अत्र शीतल भण्डारणम् अस्ति। अधुना शीतल भण्डारे यत् कदलीफलम् आगच्छति तत् जलगांवतः आगच्छति। जलगांवः मम स्थानात् 350 किलोमीटर अहम् अपि प्रयत्तमानोऽस्मि। अहं शीतल भण्डारं निर्मामि। अधुना अहम् अत्र ये कृषकाः सन्ति तां कदलीफलं वर्धयितुं प्रेरयामि। यदि तानि कदलीफलानि मम स्थाने रोप्यन्ते तहिर् जलगांवतः कदलीफलम् आनयित्वा शीतल भण्डारेषु स्थापयितुं ततः ईरान् देशं प्रति निर्यातयितुं रसदः न्यूनीकरिष्यते। अयं द्वितीयः प्रयोगः अस्माभिः कृतः, अद्यापि न आरब्धः। 30,000 लीटर् अस्माकं च बचत दुर्गस्य महिलाभिः सह मम समागमः आसीत्। मया SRLM जनाः अपि आहूताः आसन्। अतः मया तेभ्यः सूचितं यत् वयं तादृशस्य त्राणदुर्गस्य भगिनीनां सङ्ग्रहेण प्रेरयिष्यामः। गोमहिष्याभ्यां यत् ग्रहीतुमिच्छन्ति तानि दास्यन्ति। तेभ्यः च यत् क्षीरं निर्गमिष्यति तत् अस्माकं वनस्पतौ अत्र आगमिष्यति। न मम विचारः यत् यदा वयम् अस्माकं प्रत्येकस्मिन् सत्रे अस्माकं प्रधानमन्त्रिणा आहूताः भवेम, चायस्य जलस्य च विषये भिन्नाः अवस्थाः आह्यन्ति। तदा सः उक्तवान् आसीत् यत् सर्वकारस्य योजना प्रचलति एव। तेषां माध्यमेन विकासस्य धनं जनानां कृते गच्छति, तेषां विकासः अपि भवति। परन्तु भवान् स्वस्य कृते किमपि कर्तुं शक्नोति वा? यदि भवान् स्वपक्षतः किमपि योगदानं दातुं शक्नोति तर्हि मम कृते एतस्मात् अधिकं सुखं किमपि न भविष्यति। ततः परं च अस्माभिः एषः प्रयासः आरब्धः। यदि अस्माकं ग्रामस्य पार्श्वे यत् नगरम् अस्ति तत् भवद्भिः तस्मिन् नगरे किं विक्रियते इति द्रष्टव्यम्। यथा मम मण्डलं मुम्बै समीपे अस्ति। मुम्बै मण्डलस्य जनसङ्ख्या अस्माकं महाराष्ट्र जनसङ्ख्यायाः प्रायः 22% अस्ति। अस्माकं एतावता जनसङ्ख्या अस्ति, परन्तु अस्माकं समस्या अस्ति यत् प्रतिदिनं प्रातःकाले यत् दुग्धं सेव्यते तत् अन्यस्मात् मण्डलात् आगच्छति। अतः अधुना अस्माकं चिन्तनम् अस्ति यत् यत् बहिः आगच्छति तत् किमर्थं न अत्र करणीयम्। येन अस्माकं कृषकाः ये तत्र सन्ति ते समर्थाः भवेयुः। तथा च अहं सल्लाहं न वदामि, किन्तु एकां सूचनां निश्चितरूपेण दास्यामि नागेन्द्रजी। अहं सर्वदा अस्माकं चिन्तनं कृतवान् यत् SSG इत्यस्य महिलाः ये कार्यं कुर्वन्ति अतः किमपि दुष्टं न भवति। परन्तु यदा पापड़ निर्माण कार्यं प्रारभ्यते तदा सर्वे बचत दुर्गाः पापड़ निर्माण कार्यं कुर्वन्ति। यदि त्वम् आचार निर्माणं कार्यं करोषि तर्हि सर्वे आचार निर्माणम् आरभन्ते। एवं यदि कश्चित् एकं वस्तु गृहीतवान् तर्हि सर्वे बचत दुर्गाः समानं कार्यं कुर्वन्ति। सः किं कुर्यात्? यदि भवन्तः पापं कर्तुम् इच्छन्ति तर्हि कश्चित् उराद् प्राप्ते प्रयुक्तं किञ्चित् द्रव्यं तृतीयेन अन्यत् किमपि कर्तव्यम्। उराद् पापड़ इत्यत्र प्रयुक्तानि वस्तूनि द्वितीयेन कर्तव्यानि, तृतीयेन च अन्यत् किमपि कर्तव्यम्। वयं तत् न कुर्मः। अधुना मम यत् कास्ट् अस्ति तत् अस्ति यत् यदि अस्माकं कास्ट् मध्ये एकः व्यक्ति रिक्षां गृह्णाति तर्हि सर्वे जनाः केवलं रिक्षां गृह्णन्ति। मया बहुवारम् उक्तं, भ्राता त्वया पङ्क्चर् दुकानं स्थापयितव्यम्। एकं तेलस्य दुकानम् उद्घाटयन्तु। अस्माकं बचतगढस्य जनाः सन्ति। यदि भवान् तान् किमपि उत्तमं कर्तुं प्रेरयति तर्हि जनानां मध्ये निश्चितरूपेण उत्तमः सन्देशः गन्तुं शक्नोति। अस्माकं सङ्कल्पं कः करोति? तेषु आत्मनिर्भरताम् आनेतुं वयं यत् संरचनां कुर्मः
वयम् अवश्यमेव समर्थं प्राप्नुमः। यदि च वयम् एवं कुर्मः तर्हि कर्तुं सुकरं भविष्यति। कौशल विकास मन्त्रालये मन्त्रिणा सह मिलितवान् अहं तान् अवदम् यत् भवद्भिः किं कृतं, त्वया प्रतिमानं कृतं, जनानां कृते यत् कौशलं वर्तते तत् विकसितव्यम् अस्ति। परन्तु मम तस्मै सुझावः आसीत् यत् मम इदानीं गोदामम् अस्ति, अत्र भवतः केचन उद्योगाः भविष्यन्ति, अतः ते उद्योगाः भिन्नाः स्यात्। कस्यचित् वस्त्रस्य किञ्चित् व्यापारः भविष्यति, अतः यत्र कौशल विकास द्वारा तेभ्यः कौशलं दीयते तत्र तानि कौशल्यं तेषु कार्येषु दातव्यम्। ये पूर्वमेव सज्जाः सन्ति तत्र किं भवति, तत्रत्यः स्थानीयजनाः ते अकुशलं कार्यं प्राप्नुवन्ति, ये च नगरात् आगच्छन्ति ते कौशलस्य कार्यं प्राप्नुवन्ति यतः तेषां कौशलं नास्ति। तथा च अस्माकं कौशल विकास कार्यक्रमः अपि अस्ति यत् तेषाम् अत्र यः रोजगारः अस्ति सः तत्र न स्यात्। ते अध्ययनं कर्तुं असमर्थाः सन्ति, ते प्रशिक्षणं प्राप्तुं समर्थाः न सन्ति। अतः किञ्चित् परिवर्तनं कृत्वा यदि वयं जनाः येषां तत्र रोजगारः अस्ति, अतः यदि वयम् एवं कार्यं करिष्यामः तर्हि निश्चितरूपेण मम विश्वासः अस्ति यत् 7 दिनेषु भवद्भिः अत्र प्राप्तं मार्गदर्शनस्य किञ्चित् अपि आत्मसातीकरणेन तर्हि भवन्तः कार्यं कृतवन्तः अस्माकं कृते अल्लाह एकः आनन्ददायकः स्वप्नः भविष्यति, वयम् अधिकम् आनन्दं प्राप्नुमः। अतः भवतः सर्वेषां सर्वाणि सुविधानि न सन्ति, किञ्चित् वा परस्य वा अभावः। एतावता वारं भवन्तः जनाः अपि अवश्यं श्रुतवन्तः। अहम् अपि सर्वदा वदामि यत् स्वप्नेषु जीवनं येषां सन्ति तेषां कृते एतत् वस्तु उपलभ्यते। पक्षायः किमपि न भवति मित्र, साहसेन पलायनं भवति, न कश्चित् उड्डयनं निवारयितुं शक्नोति, येषां साहसं वर्तते। वृक्षे उपविष्टः पक्षी इव सः पक्षी वृक्षस्य शाखायां न विश्वसिति, यः ऊर्ध्वं सः उपविशति सः शाखायाः आश्रितः न भवति, सः स्वपक्षेषु विश्वसति, सः जानाति यत् अधस्तात् छिन्नमपि भग्नमपि मम पक्षाः सन्ति, ये मां न पतन्ति इति। अतएव यदा त्वं त्वयि एतत् साहसम् आनयसि तदा त्वाम् उड्डयनं कोऽपि न निवारयितुं समर्थः भविष्यति। अतएव पक्षस्य आवश्यकता नास्ति, परन्तु साहसस्य आवश्यकता वर्तते। अन्ते वक्ष्यामि एतावत्, जन्म निश्चितं मृत्युः अपि निश्चितं, यदि कर्माणि शुभानि तर्हि अस्मरणपि निश्चितं, यदि कर्माणि शुभानि तर्हि अस्मरणपि निश्चितम्। एतादृशं कार्यं कुरुत यत् भवतः 5 वर्षस्य अवधिः सरपञ्चस्य एव भवति, तर्हि भवतः जीवनपर्यन्तं कोऽपि न विस्मर्तव्यः। जनाः भवन्तं सर्वदा स्मरिष्यन्ति, भवन्तः एवं कार्यं कुर्वन्ति, इतः भवद्भ्यः शुभेच्छा। अहं च मम वचनद्वयं समाप्तं करोमि। जय हिंद, जय भारत।